वीक्षकाः वार्तावल्याम् अद्य अस्माभिः साकं विशेषसंवादाय उपस्थितः अस्ति महान् प्राच्यविद् संस्कृतविद्वान् नन्दकिशोर पत्तरकिनेवर्यः। आचार्यवर्य, वार्तावली कार्यक्रमे भवतां हार्दं स्वागतमस्तु। नमो नमः। नमो नमः। आचार्यवर्य, सर्वादौ प्रष्टुमिच्छामि यत् भवान् भारतीय रिजर्व बैंक इत्यत्र प्रायः 38 वर्षाणि यावत् उद्योगी आसीत्। सहैव संस्कृतम् अधीतवान्, संस्कृतक्षेत्रे बहुभिः सम्मानैः अपि सभाजितः अस्ति भवान्। संस्कृताध्ययने लेखने च भवतः रुचिः कथम् उत्पन्ना? उपाधिपरीक्षाम् उत्तीर्य अहं रिजर्व बैंक मध्ये मया प्रवेशः कृतः। तदा यदा संस्कृतविषये मम रुचिः आसीत् तेन अहं प्रचोदितः संस्कृतभाषाप्रचारिसभायां तत्र गत्वा संस्कृतस्य किञ्चित् विचारः किञ्चित् चिन्तनं तत्र भवति स्म। तस्मिन् विषये मया तत्र सहभागः गृहीतः। संस्कृतभाषाप्रचारिसभायां यदा मम प्रवेशः जातः तदा संस्कृतभाषाप्रचारिसभायाः संस्कृतभवितव्यं नाम एकं मुखपत्रमासीत्। तस्मिन् मुखपत्रे मया लेखनं प्रारब्धम्। एतादृशं संस्कृतविषये मम कार्यशीलत्वं तत्र वर्धितमासीत्। आचार्यवर्य, सद्यैव भवता लिखितं पुस्तकं प्राच्यप्रभा भारतविद्या च इति लोकार्पितं गतं। किमस्ति अस्य ग्रन्थस्य वैशिष्ट्यम्? एतस्य ग्रन्थस्य इदं वैशिष्ट्यं वर्तते यतोहि विश्वप्राच्यविद्यापरिषदः प्रथमम् अधिवेशनं पारिनगरे ईसवीये 1873 वर्षे जातं। तदनु प्राच्यविद्याध्ययनं यद् यूरोप देशे प्रारब्धं तत्र प्राच्यविद्यायां ये रताः पाश्चात्याः पंडिताः, जर्मन फ्रेंच आङ्ग्लपण्डिताः, तेषाम् अध्ययनं प्रति अधिवेशने प्रत्येकम् अधिवेशनं स्फुटमासीत्। ततः आरभ्य शतवर्षात्मकः कालखण्डः तत्र जातः। तर्हि 1973 वर्षमितं यावत् यूरोपदेशे यानि प्राच्यविद्यायाः विश्वप्राच्यविद्यायाः परिषदः यानि अधिवेशनानि जातानि तेषु अधिवेशनेषु यत् वैदुष्यं फ्रेञ्च जर्मन डच् इटालियन् विदुषां प्रस्फुटितमासीत् तस्य वैदुष्यस्य एकम् ऐतिह्यं समालोचनं मया तत्र लिखितं। एतत् तस्य पुस्तकस्य वैशिष्ट्यं वर्तते। अस्मिन् वैदुष्ये विदुषां कापि वैदुष्यस्य परम्परा दृश्यते। तदपि तत् वैशिष्ट्यम् एतावधि शतवर्षात्मके काले 19 अधिवेशनानि सञ्जातानि। तत्र यूरोपीय विद्वद्भिः सह भारतीयाः विद्वांसाः अपि तत्र भागं गृह्णन्ति स्म। तेषामपि वैदुष्यं तत्र प्रकटितं दृश्यते। अनेन तत्र प्राच्यविद्यायाः तदङ्गभूतायाः भारतविद्यायाः कापि अनन्या परम्परा तत्र अवलोकयितुम् अस्माभिः शक्यते। मान्यवर, प्राच्यविद्या, भारतविद्या, संस्कृतविद्या इत्येतेषां पदानां तात्पर्यं किमस्ति? प्राच्यविद्या, भारतविद्या, संस्कृतविद्या इति पदत्रयम् अन्योन्याश्रयेण सम्बध्यते। प्राच्यविद्या नाम प्राच्यदेशेषु पूर्वदेशेषु या संस्कृति, कला, धर्म, तत्त्वज्ञान आदि प्रसृतमासीत् तेषाम् अध्ययनं प्राच्यविद्यायाम् अन्तर्भूतं वर्तते। भारतविद्या नाम भारतभूभागेषु या कला, संस्कृतिः, धर्म, तत्त्वज्ञानं, साहित्यञ्च प्रसृतं एतेषां सर्वेषाम् अध्ययनं भारतविद्यायाम् अन्तर्भूतं विद्यते। संस्कृतविद्या नाम संस्कृतभाषायां तत् अंतर्गत पालिप्राकृतादि भाषायां ये ग्रन्थाः संस्कृतभाषायां विरचिताः वर्तन्ते अथवा पालिभाषायां प्राकृतभाषायां विरचिताः वर्तन्ते ते भवतु नाम मुद्रिताः वा मातृकास्थिताः तेषाम् अध्ययनं संस्कृतविद्यायां तत्र तेषाम् अध्ययनम् अन्तर्भूतं विद्यते। मम अग्रिमः प्रश्नः अस्ति यत् पाश्चात्यदेशे भारतीयज्ञानपरम्परायाः संस्कृतेश्च विषये कीदृशी दृष्टिः अस्ति? पाश्चात्यानां प्रभावश्च कथमस्ति? संस्कृतस्य पाश्चात्यानां बोधः 18 शतकस्य उत्तरार्धे एव जातः। यथा कलकत्ता नगरे सर् विलियम् जोन्स् महोदयेन एशियाटिक् संस्था स्थापिता
तत्र एकं भाषणं तेन प्रदत्तं। तस्य भाषणावसरे सः उक्तवान्, संस्कृत वाट् एवर् बीट्स् एंटिक्विटी इज ऑफ ए वंडरफुल ओरिजिन, इट इज मोर परफेक्ट देन ग्रीक, मोर कॉपियस देन लैटिन एंड मोर एक्सक्विजिट देन ईदर। संस्कृतभाषायाः परिपूर्णत्वं विज्ञाय पाश्चात्याः संस्कृतं प्रति आकृष्टाः, संस्कृतस्य ग्रन्थाः तत्र पाश्चात्यदेशं गताः, तैः संस्कृतस्य व्याकरणसुबद्धं संस्कृतगतं तत्त्वज्ञानं शास्त्राणि आलोड्य तेषां मध्ये संस्कृतविषये काचन अनुकूलता वा तत्र रुचिः सञ्जातः। तत्र या भाषाः यूरोपदेशे वर्तन्ते स्म, तेषां तौलनिकमध्यं विधाय तेषां प्रवृत्तिः समजायत। तेन कंपैरेटिव फाइलॉजी तौलनिकं भाषाशास्त्रं नाम एका ज्ञानशाखा तैः प्रवर्तिता। आचार्यवर्य, पाश्चात्य विद्वद्भिः चिन्तिता संस्कृताध्ययनस्य रीतिः इति विषये अस्मद्दर्शकान् बोधयतु कृपया। संस्कृतस्य अध्ययनस्य पाश्चात्यैः एका रीतिः तत्र प्रमाणिता वर्तते, प्रसृता वर्तते, सा तु सचिकित्सा वृत्तिः। तत्र तौलनिकीं दृष्टिम् आधृत्य या भाषाः तत्र वर्तन्ते, लैटिन ग्रीक इत्यादयः, तासां भाषाणां संस्कृतभाषया तुलनां कृत्वा तत्र तासु भाषासु किमपि साम्यं विद्यते इति तेषां रीतिः आसीत्, इति तेषां मतम् आसीत्। तस्य अध्ययनं तैः विहितम्। अन्यच्च संस्कृते विशिष्य वेदवाङ्मये देवतावर्णनं विद्यते। तत्र पाश्चात्य पुराविद्यायां तत्र मैथालजी मध्ये देवतानां नामानि सन्ति। तर्हि ताः देवताः, वैदिकदेवताः, एतासां देवतानां तत्र तौलनिकं मध्यं विधाय तैः तौलनिकं पुराणशास्त्रम् इति एका ज्ञानशाखा तैः संवर्धिता। तस्य संस्कृतस्य अध्ययनस्य तत् दृष्टफलं वर्तते। आचार्यवर्य, अस्मत् कार्यक्रमाय भवता समयः कल्पितः, तदर्थं वार्तावलीदलपक्षतः, दूरदर्शनपरिवारपक्षतः अहं धन्यवचांसि ज्ञापयामि। नमो नमः। इदं मे महद्भाग्यं यत् वार्तावल्याः कार्यक्रमे अहम् आहूतः। अहं तदर्थं वार्तावलीदलाय मे नमो नमः।